श्री गणेशाय नमः श्रीमद्दत्तात्रेयगुरवे नमः अथ ध्यानम् श्लोकदिगम्बरम् भस्मसुगन्धलेपनम् चक्रम् त्रिशूलम् डमरुगदा च पद्मासनस्थौ रविसोमनेत्रम् दत्तात्रयम् ध्यानमभीष्टसिद्धिदम् काशायवस्त्रं करदंडधारिण करदण्डधारिण कमण्डलुम् पद्मकरेण शङ्खम् चक्रङ्गदाभूषितभूषणाढ्यम् श्रीपादराजौ शरणम् प्रपद्ये कृते जनार्दनो रघुनन्दनः द्वापारे रामकृष्णौ च कलौ ॐ नमो जी विघ्नहरा गजानना गिरिजाकुमारा कुमारा जय जया जी लम्बोदरा एकदन्ताशूर्पकर्णा श्लोक त्रिमूर्तिराजा गुरुतूचि माझा कृष्णातिरीवासकरुनि ओजा सद्भक्त तेथे सद्भक्ततेनन्द